श्री भगवान उवाच अशोच्यान् अन्वशोषस्त्वं प्रज्ञवादं च पाशसे गतासु न गतां पुरुषा नानुशोचन्ति पण्डिताः नात्व एवां जातु नासं नात्वं नेमे च नादिपाः नाचैव न भविष्यामः सर्वे वयमता परं देहिनो अस्मिता देहे कौमारं यौवनं जरा तथा देहांतरा प्राप्ति धीरसतना मुह्यति माता पशस्तु कौन्तेया शीतोष्ण सुख दुःखदा आगमापायिनो अनित्याः तान्तीति चक्ष भारत यं हीनावतयन्ति एते पुरुषं पुरुषर्षभा समदुःखा सुखं धीरं सौमृतत्वाय कल्पते न सतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दुष्टो अन्तस्त्वा अन्योस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वं निदं ततं विनाशम् अव्ययस्य न कश्चित् कर्तुमर्हति अन्तवन्ता इमे देहा नित्यस्य उक्ताः शरीरिणः अनाशिनो अप्रमेयश्च तस्मादुद्यस्व भारतां या एनं वेति अन्तारं यश्चैनं मन्यते अतम् उभौतो न विजानीतो नायमन्ति नान्यते।